अथ श्री कालभैरवाष्टकम्। देवराज्यसेव्यमाने पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं काले कालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। ॐ कालभैरवाय नमः। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं। नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं। वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं। खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं। चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं। मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं। मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं। यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम्। अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं। खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं। छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं। हौं हं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं। वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं। पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम्। एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं। रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं। हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं। नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं। टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं। भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं। नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं। सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं। भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं। भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं। विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं। स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं। काशिकापुराधिनाथ काल भैरवं भजे। रत्नपादुका प्रभाभिराम पादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं। मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ काल भैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम्। अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ काल भैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं। नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ काल भैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं। शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं। सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं। दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं। पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं। रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं। घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं। कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं। तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं। लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं। धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं। रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं। नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं। वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं। खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं। चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं। मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं। मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं। यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम्। अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं। खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं। छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं। हौं हं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं। वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं। पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम्। एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं। रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं। हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं। नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं। टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारम्। भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं। भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं। दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोषघोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वचलचलचलिलाचालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चलिला चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं। हौं हं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्यसेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं। काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं। ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चलिला चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिका क्षेत्रपालम्। देवराज्यसेव्यमाने पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठं स्फीतार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं। खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं। चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं। मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं। मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं। यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम्। अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं। खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं। छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं। हौं हं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं। वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं। सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं। पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम्। एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं। रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं। हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं। नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं। टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं। भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं। नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं। सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं। भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं। नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं। कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं। भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं। विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं। स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुःनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं। भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम्। रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोषघोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सः याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्। देवराज्य सेव्यमान पावनाङ्घ्रिपङ्कजं व्यालयज्ञसूत्रमिन्दुशेखरं कृपाकरं नारदादियोगिवृन्दवन्दितं दिगम्बरं काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाद्भितारकं परं नीलकण्ठमिस्पितार्थदायकं त्रिलोचनं कालकालमम्बुजाक्षमक्षशूलमक्षरं काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्डपाणिमादिकारणं श्यामकाय आदिदेवमक्षरं निरामयं भीमविक्रमं प्रभुं विचित्रताण्डवप्रियं काशिकापुराधिनाथ कालभैरवं भजे। भुक्तिमुक्तिदायकं प्रशस्तचारुविग्रहं भक्तवत्सलं स्थितं समस्तलोकविग्रहं विनीकणन्मनोज्ञहेमकिङ्किणीलसत्कटिं काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुं स्वर्णवर्णशेषपाशशोभिताङ्गमण्डलं काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकं नित्यमद्वितीय इष्टदैवतं निरञ्जनं मृत्युदर्पनाशनं करालदंष्ट्रमोक्षणं काशिकापुराधिनाथ कालभैरवं भजे। अट्टहासभिन्नपद्मजाण्डकोशसन्ततिं दृष्टिपातनष्टपापजालमुग्रशासनम् अष्टसिद्धिदायकं कपालमालिकन्धरं काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्गनायकं विशालकीर्तिदायकं काशीवासलोकपुण्यपापशोधकं विभुं नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनं शोकमोहदैन्यलोभकोपतापनाशकं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवं ते प्रयान्ति कालभैरवाङ्घ्रिसन्निधिं ध्रुवम्। अथ श्री तीक्ष्णदंष्ट्र कालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं वृकितनखमुखं चोर्धरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोष घोषं घघ घघ घटितं घर्जरं घोरनादं कं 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 कालपाशं धृत धृत धृतिकं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटिकविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खङ्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलिला चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महन्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं कलि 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 कलितं बालकेली प्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खङ्गभेदं विषममृतमयं कालकालं करालं छं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानं हौं हौं होङ्कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं। सं संसिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयं चन्द्रसूर्याग्निनेत्रम् एं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपं रं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटा बन्धबन्धाग्रहस्तं टं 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 टङ्कारनादं त्रिदशलटलटं कामगर्वापहारं भुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम्। इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुहनाशं सुरभयहरं डाकिनी शाकिनामं नश्येद्धि व्याघ्रसम्पो हुतबलसलिले राज्यसंसस्य शून्यं सर्वा नश्यन्ति दूरं विपद इति भृशं चिन्तनात् सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः सह याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारूढगात्रं च सर्वजन्म विनिर्मितं मुकुटाग्रस्य धरं देवं भैरवं प्रणमाम्यहम्। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम्।